तस्यास्ति पृथिवी देवजनि पृष्ठे न्यायादधे। उद्बुद्ध्यस्वाग्नेयं प्रतिजागृहे परमेष्ठा पूर्ति संसृजे कामयं च अस्मिन् सद्यस्ते अद्युतरस्मिन् विश्वे देवाय यजमानस्य सीदत। સંતની જોગેન, ચલો. હા. ઘૃતસિક્ત સમિધ ધરીવે. ॐ मयन्त इद्मात्मा जातवेदस्तेन धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्ना तेन समेधय स्वाहा। इदमग्नये जातवेदसे इदं नमः। ઓમ ઓમ. સીટી જઈ દે. હા, જાઓ જાઓ જાઓ. સાનો देखी सेट दे रहा। ସଞ୍ଜୟ ଭାଇ, ଟିକେ ସହଯୋଗ କର। ତମେ ଜଣକଟା ତମେ ଧର, ତିନି ପ୍ରକାର ବର୍ଗ, ତିନି ଜଣଙ୍କୁ ଦିଅ। କୋଉଟା? ହଁ, କୋଉଟା କୁହ ତାଙ୍କୁ, କୋଉଟା କୋଉଟା ସେଟା କାହାକୁ ଦେବେ? ଯିଏ ଯିଏ ନେବେ ଟିକେ ଠିଆ ହେଇଗଲେ କିଏ ଲମ୍ବା ଚଉଡ଼ା ଦେଖାଯିବ ଟିକେ ଆମକୁ। ହଁ, କିଏ ଲମ୍ବା ନାହାନ୍ତି? ସବୁ ଟିଙ୍ଗିରି ମାଙ୍ଗିରି ତ ଅଛନ୍ତି ପିଲାମାନେ, ଆଉ କଣ? ହଁ, ଏ ପକେଇବନି କିଏ ଧରିଥ, ହାତରେ ଧରିଥ, କହିଲେ ପିନ୍ଧିବ। ପଶୁମାନକେ ଖାଇବା ହେଲେ ବଲଛି। ସମସ୍ତଙ୍କୁ ଜାଗା ପାଇଁ ତ ମିଳିଲା। ଠିକ, ଧରିକି ବସ। ଆଚ୍ଛା, ହଁ, ଇଏ ତ ଯୋଉମାନେ ବ୍ରହ୍ମଚାରୀ ବ୍ରହ୍ମଚାରିଣୀ ଅଛନ୍ତି, ଆଉ କୋଉ ଗୃହସ୍ଥ ମାନଙ୍କର ନବାର ଅଛି? ହଁ, ହାତ ଟେକିଲେ ସେ ଦେବେ। परमं पवित्रं प्रजापतिर्यत्सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिभं च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। ॐ यज्ञोपवीतमसि यज्ञस्य त्वा यज्ञोपवीतेनोपनयामि। ପିନ୍ଧି ଦିଅ, ଆଗ ମୁଣ୍ଡ ବଳେଇ ଦିଅ, ତାପରେ ସେ ଭିତରେ ବୁଝନି ହାତ। ହଁ, ବାଁ କାନ୍ଧ ଉପରେ ଯଜ୍ଞୋପବୀତ ରହିବ, ଡାହାଣ ହାତ ଭିତରେ ରହିବ ପଇତା। ବାସ୍ ହେଲା। ହଁ, ବର୍ତ୍ତମାନ ସବୁ ସୃବଧର, ସୃବଧର ପଞ୍ଚଘୃତ ଆହୁତି ଦିଅ, ଟିକେ ବିଞ୍ଚି ଦେଲେ ଅଗ୍ନିକୁ ପ୍ରଜ୍ୱଳିତ କର। ଓମ୍ ଅୟଂ वर्धस्व चिद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसे नाम्नाधीन समेधय स्वाहा। इदमग्नये जातवेदसे इदं मम। ॐ अयं तैत्मात्मा जातवेदस्तेन धस्व वर्धस्व चिद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसे नाम्नाधीन समेधय स्वाहा। इदमग्नये जातवेदसे इदं मम। ॐ अयं तैत्मात्मा जातवेदस्तेन धस्व वर्धस्व चिद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसे नाम्नाधीन समेधय स्वाहा। इदमग्नये जातवेदसे इदं मम। ॐ अयं तैत्मात्मा जातवेदस्तेन धस्व वर्धस्व चिद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसे नाम्नाधीन समेधय स्वाहा। इदमग्नये जातवेदसे इदं मम। ॐ अयं तैत्मात्मा जातवेदस्तेन धस्व वर्धस्व चिद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसे नाम्नाधीन समेधय स्वाहा। इदमग्नये जातवेदसे इदं मम। ସୃବ ରଖିଦେବେ, ଜଳ ସିଞ୍ଚନ ପୂର୍ବ ପଟେ ଦେବେ ଜଳଧାର। ଓମ୍ ଆଦିତେନୁମନ୍ୟସ୍ୱ ପଶ୍ଚିମରେ, ଓମ୍ ଅନନ୍ତେନୁମନ୍ୟସ୍ୱ ଉତ୍ତର, ଓମ୍ ସରସ୍ୱତ୍ୟನುମନ୍ୟସ୍ୱ ଚାରିପଟେ, ॐ देव सविता प्रसुवयज्यं प्रसुवयज्यपतिं भगाय दिव्यो गन्धर्वः कीतपुकीतं नातु वाचस्पतिर्वाचं नास्वदतु। ସର୍ବଧରନ୍ତୁ ପ୍ରଥମ ଆହୁତି ଯଜ୍ଞକୁଣ୍ଡର ଉତ୍ତର ଭାଗରେ, ଦ୍ୱିତୀୟ ଦକ୍ଷିଣରେ, ବାକି ସବୁ ମଝିରେ। ସମସ୍ତେ ସ୍ୱାହା ଉଚ୍ଚାରଣ କରିବେ। ଓମ୍ ଅଗ୍ନୟେ ସ୍ୱାହା ଇଦମଗ୍ନୟେ ଇଦଂ ନମଃ। ଓମ୍ ସୋମାୟ ସ୍ୱାହା ଇଦଂ ସୋମାୟ ଇଦଂ ନମଃ। ଓମ୍ ପ୍ରଜାପତୟେ ସ୍ୱାହା ଇଦଂ ପ୍ରଜାପତୟେ ଇଦଂ ନମଃ। ॐ इन्द्राय स्वाहा इदम् इन्द्राय इदं नमः। ॐ भूरग्नये स्वाहा इदमग्नये इदं नमः। ॐ भुवर्वायवे स्वाहा इदं वायवे इदं नमः। ॐ स्वरादित्याय स्वाहा इदमादित्याय इदं नमः। ॐ भूर्भुवः स्वरग्निर्वायुः। अग्निवायुवादित्येभ्यः ଇଦଂ ନମଃ। ଘିଅ ସହିତ ସୃଷ୍ଟପୁତ୍ର ଆହୁତି, ଅନ୍ନ ଟିକେ ସୁର୍ବରେ ରଖିବେ। ॐ यदस्य कर्मणोऽत्यरीचं यद्वा न्यूनमिहाकरम् अग्निष्टशिष्टकृद्विद्या सर्वं सृष्टं सुहुतं करोतु मे। अग्नये शिष्टकृते सुहुताहुते सर्वप्रायश्चित्ताहुतीनां कामानां समर्धयित्रे सर्वान् कामान् समर्धय स्वाहा। इदमग्नये शिष्टकृते इदं नमः। ॐ स्वाहा। इदं प्रजापतये इदं नमः। ବାସ୍, ମୁଁ ମନ୍ତ୍ର ପଢୁଛି, ଆପଣମାନେ ଆହୁତି ଦେଇ ଚାଲିବେ। ॐ प्राच्यादिशः शालाय नमो महिम्ने स्वाहा। ॐ देवेभ्यः स्वाहेभ्यः स्वाहा। ॐ दक्षिणाय दिशः शालाय नमो महिम्ने स्वाहा। ॐ देवेभ्यः स्वाहेभ्यः स्वाहा। ॐ प्रतीच्यादिशः शालाय नमो महिम्ने स्वाहा। ॐ देवेभ्यः स्वाहेभ्यः स्वाहा। ॐ उदीच्यादिशः शालाय नमो महिम्ने स्वाहा। ॐ देवेभ्यः स्वाहेभ्यः स्वाहा। ॐ ध्रुवाय दिशः शालाय नमो महिम्ने स्वाहा। ॐ देवेभ्यः स्वाहेभ्यः स्वाहा। ॐ ऊर्ध्वाय दिशः शालाय नमो महिम्ने स्वाहा। ॐ देवेभ्यः स्वाहेभ्यः स्वाहा। ॐ दिशो दिशः शालाय नमो महिम्ने स्वाहा। ॐ देवेभ्यः स्वाहेभ्यः स्वाहा। ॐ वास्तुष्पते प्रतिजानीह्यस्मान् स्वावेशो अनमेवो भवानः यात्वेमहे प्रतरणो प्रतितन्नो जुषस्व शं नो भवद्धिपदे शं चतुष्पदे स्वाहा। ॐ वास्तुष्पदे प्रतरणो न एगिगयस्पानो गोभिरश्वभिरिन्दो अजरासस्ति सख्ये श्यामपितेव पुत्रान् प्रतिनो जुषस्व स्वाहा। ॐ वास्तुष्पदे शक्मया संसराति साक्षी महिरणभया गातुमत्या पाहि क्षेमभूतयोगे अरङ्गायूयं पात स्वस्तिभिः सदानः स्वाहा। ॐ अमेव वास्तुष्पदे विश्वरूपाण्याविसन् सखा सुषेवैरिनः स्वाहा। ॐ अग्निमिन्द्रं बृहस्पतिं विश्वाश्च देवानुभावये। सरस्वतीं च वाजिं च वास्तु मे दत्तवाजिनः स्वाहा। ॐ सर्पदेव जनां सरिवान् हिमवन्तं सुदर्शनं वशुंश्च रुद्रानादित्यानीशारं जगदैः सह एतान् सर्वान् प्रपद्येऽहं वास्तु मे दत्तवाजिनः स्वाहा। ॐ पूर्वाह्नमपराह्नं चूहौ मध्यं दिनासः प्रदोषवर्धरात्रं च व्युष्टं देवीं महावताम् एतान् सर्वान् प्रपद्येऽहं वास्तु मे दत्तवाजिनः स्वाहा। ॐ कर्तारं च विकर्तारं विश्वकर्माणमूषरींश्च वनस्पतीन् एतान् सर्वान् प्रपद्येऽहं वास्तु मे दत्तवाजिनः स्वाहा।